नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। अद्य विष्णुसहस्रनाम इति ग्रन्थस्य पञ्चविंशतितमः श्लोकः चर्च्यते। पञ्चविंशति 25th श्लोक of विष्णु सहस्रनाम। वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः इति। अत्र वसुः इति एकं नाम 104 नाम संख्या 100 नामानि समाप्तानि 100 names were finished till now. We discussed about 100 names of Vishnu. बहुनि दिनानि जातानि, प्रायशः शतदिनानि अपि जातानि. Maybe we completed 100 days. तर्हि अधुना वसुमनाः इति अस्ति। किमपि पूर्वं श्रुतम् अस्ति वा इति अवलोकयन्तु। पहले कभी सुने थे क्या ऐसा नाम? ऐसा चिंतन करो। वसुः, वसुमनाः, सत्यः, समात्मा, सम्मितः, समः, अमोघः, पुण्डरीकाक्षः, वृषकर्मा, वृषाकृतिः इत्येवं नामानि सन्ति। इतः पूर्वम् अस्माभिः चर्चायां किं किं चर्चितम्, इससे पहले हम यही चर्चा किए थे। तत्र अच्युतः इति विषये चर्चितम्। अच्युतः पिछले श्लोक में 24th श्लोक मध्ये अच्युतः न च्युतः यः, कोई एरर जिसमें नहीं है, वैसे कोई चीज है। यदि तादृशं वस्तु यदस्ति अत्र अथवा सर्वत्र यदस्ति, जो कभी एरर्ड इति नास्ति, तादृशम् अच्युतः इति। वृषाकपिः इति विषये अस्माकं कृते अस्माकं कामनाः यद् याः सन्ति तत्सर्वं वर्षयति इति वृषा। कपिः इत्युक्ते वराहः इति अत्र दृष्टं। वराहस्य कृते वृषाकपिः इति नाम स्वीकृतं। वराह के लिए वृषाकपि ऐसा नाम लिया गया है। एतद् विषये अस्माभिः किञ्चित् चर्चितं। पुनः अमेयात्मा इत्युक्ते यस्य मापनं कर्तुं न शक्यते, जिसका मापन नहीं कर सकते। मापनम् इत्युक्ते स्केल्, यस्य किमपि स्केल् नास्ति इति विषये अपि बहु चर्चितं। यथा एकं सेण्टिमीटर् अपि वयं स्केल् कर्तुम् इच्छामः। 1 सेण्टिमीटर् मध्ये 10 मिलिमीटर्स् भवन्ति। 10 मिलिमीटर्स् मध्ये कति नानोमीटर्स् भवन्ति? पुनः ततः अपि एवमेवं गच्छामः तर्हि बहु अस्ति तत्रैव। 1 सेण्टिमीटर् मध्ये अपि बहु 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 अनंत अनंत तत्र विभागाः भवन्ति। अनंत विभाग हो सकते हैं। एवं अपि अस्ति विषयः। तर्हि तदेव चर्चितं। केवलम् एकं लघु वस्तु 0 to 1 मध्ये कति संख्याः भवन्ति? 0 से 1 तक कितना संख्या रहते हैं? 0.000000 इति अनंत शून्यानंतरम एकम। अनंत शून्य के बाद एक आ जाता है तो 0 के बाद वाला संख्या आता है। तर्हि इत्युक्ते शून्यतः 1 पर्यन्तमेव मापनं बहु कष्टमस्ति खलु। शून्य से 1 पर्यंत ही मापन करना बहुत कठिन है। तर्हि अमेयात्मा इति विषये, अमेयम् इत्युक्ते यस्य मानं नास्ति, जिसको माप नहीं सकते हैं, वो अमेय, अमेयः इति विषये चर्चितमासीत्। पुनः सर्वयोगविनिसृतः इति, सर्वविध संबंधैः वर्जितः, सभी प्रकार के संबंधों से वो विमुक्त है। बंधनेन विमुक्तः इति, किसी बंधन से विमुक्त है, एवं चर्चितमासीत्। यथा बुद्धि मनसि यथा आगतम, हमारे बुद्धि और मन में जितना
आया उतना ही चर्चा किए थे। किन्तु एकैकस्य नाम्नः अवगमनं सञ्जातम् इति तु तत्क्षणं न भवति। इस नाम को मैं समझ लिया, इस नाम का अर्थ मुझे समझ में आ गया, ऐसा तो नहीं हो सकता है। तत्क्षणं न भवति। अस्तु, अद्य वसुः इति नाम स्वीकृत्य चर्चां कुर्मः। वसुः। वसुः इति नाम कुत्रापि श्रुतं वा? कभी पहले कभी सुने थे क्या वसुः? अथवा कस्यापि नाम वसुधा इति महिलानां नाम भवति किल किम् अस्ति? तदेव। वसुधा इति महिलानां ओ नाम वसुधा इति भवति। अस्ति। आम्। वसुधा इति नाम श्रुतं। पुनः कस्यापि नाम वासुदेवः अस्ति इति चिन्तयतु। हे वासु, हे वासु इति अ, आह्वयन्ति। हे वासु ऐसा बुलाते हैं। पुनः वसु इति विषये अन्यत्र कुत्र अष्टवसु अष्टवसु अस्ति खलु। ओहो, अष्टवसु के सन्ति? अष्टवसु, आठ वसु कौन-कौन से हैं? नामं तु अहं न जानामि, किन्तु अष्टवसु अस्ति। हाँ, हा, भीष्मपितामह तत्र एका शान् आसीत्। हा किं शान्तनु गङ्गा इति एषः किमपि वदति। हा अ, हा हा हा, तेषां अ, पुत्र अष्टवसु। ओह! आम् शान्तनु पुनः गङ्गायाः पुत्रः इति वा? आम् आम्, ओहो! श्रापित आसीत् ते, अतः ते कामधेनु गौ किं चौर्यं कृतवान् खलु, अतः वसिष्ठमुनिः शापं दत्तवान्। अतः हाँ, अस्तु, अष्टवसु इति प्रसिद्धमस्ति। आठ वसु हैं ऐसा प्रसिद्ध है। तद्विषये अपि किञ्चित् पश्यामः किमस्ति अष्टवसवः के सन्ति इति। पुनः अत्र वसु इति नाम विष्णोः कृते किमर्थमस्ति, विष्णु के लिए वसु नाम क्यों लिया गया है? वसु शब्दस्य कोशः किं वदति? कोश, विविध कोशों में क्या-क्या है वसु शब्द के बारे में? एतत् सर्वम् अवलोक्य पश्यामः। अधुना भाष्ये पश्यामि। अत्र विष्णुसहस्रनाम भाष्यं, शङ्करभाष्यम् अस्ति मम समीपे। तदेकवारं पश्यामि। वसन्ति सर्वभूतानि अत्र, सर्वभूतानि अत्र वसन्ति, सारे भूत यहाँ पर रहते हैं। तेष्वपि, त्वेषु, तेषु अयमपि वसति वा? तेषु तेषु सर्वेषु भूतेषु, उन सारे भूतों में, इन ऑल लिविंग थिंग्स, ही तत्र लिव्स इन ऑल लिविंग थिंग्स, सः सर्वेषु भूतेषु निवसति इति वसुः, अथवा सर्वाणि भूतानि तस्मिन् निवसन्ति। ऑल लिविंग थिंग्स लिव इन हिम इति वसुः, अथवा ही लिव्स इन ऑल लिविंग थिंग्स इति वसुः। एवं तत्र वसन्ति सर्वभूतानि, वास करते हैं सारे भूत अत्र इति वसुः। तत्र वस् इति धातुः तत्र एवमस्ति। पुनः वसूनां पावकश्चास्मि इति गीतायामपि आगतम्। वसुओं में मैं अग्नि हूँ। अष्टवसु वसवः खलु, आठ वसु है ना? आम् तत्र अष्टवसवः सन्ति। तत्र वसूनां पावकः, वसु, अष्टवसु में मैं अग्नि हूँ, अग्नि इति भगवद्गीतायामपि एकं तत्र वचनम् आगतं, दशमे अध्याये 23तमे श्लोके। तत्र पुनः किमस्ति अग्रे? अग्रे वसुमनाः इति अस्ति। भाष्ये एतावदस्ति, वसन्ति सर्वभूतानि अत्र, सारे भूत इसमें वास करते हैं। सर्वभूतेषु एषः वसति, सारे भूतों में ये वास करता है। तर्हि अष्टवसवः के इति पश्यामः। एकवारम् अहं पश्यामि। ओहो, आप, ध्रुव, सोम, धारा, अनिल, अनल, प्रत्युष, प्रत्युष, प्रत्यूष, प्रभास इति। प्रभास इति तत्र
अष्टवसवः इति। यथा आप इत्युक्ते जलं, वाटर्। ध्रुव इत्युक्ते तत्र उत्तरध्रुवे यः यद् नक्षत्रं भवति, पोल् स्टार् इति। ध्रुव, आप, ध्रुव, सोम। सोम इत्युक्ते मून्। यः तत्र भारतीयचिन्तनानुगुणं यः औषधीनां पोषकः, सस्यों का जो पोषक है उसी को सोम कहा जाता है। तर्हि सोमः इति। पुनः कः अस्ति? धारा। धारा इत्युक्ते पृथ्वी। धारणं यः करोति सा धारा पृथ्वी। अनिल, अनिलः विण्ड्, अनलः फयर्। तर्हि पुनः प्रत्यूष, डौन् इति किमपि अस्ति, DAWN इत्युक्ते अहं न जानामि। एण्ड् प्रभास, लैट् इति एवम् अस्ति अष्टवसूनां विषये। तर्हि अत्र अष्टवसूनां विषये किमपि इतोपि लभ्यते वा इति पश्यामि। यथा पृथिवी, अग्नि, वायु, अंतरिक्ष, पुनः आदित्य, चंद्र, अनल, नक्षत्रम्। ओहो, अस्तु। आदि, पृथिवी, अग्नि, वायु, अंतरिक्ष। अंतरिक्षः अपि एतत् सर्वम् अष्टवसवः इति अत्र अस्ति। पुनः किमपि कोशे पश्यामः चेत् इतोपि विस्तारः ज्ञायते। कोश में देखते हैं तो और भी विस्तार रूप से समझ पाएंगे किमस्ति इति। वसुः इति अहम् अन्विषामि कोशे। पुनः वासुदेव इति नामापि वसुः इति शब्देन आगतम् इति। वसु शब्द से ही वासुदेव नाम भी आया है, अभी उच्यते वसुदेवः इति। एकं क्षणम्, अत्र अड्वर्टैस्मेण्ट् आगच्छति दूरवाण्यां। किमपि कोशं पश्यामि, कोई कोश देख रहा था। अस्तु, वसु शब्दः नपुंसकलिङ्गे अस्ति। वसन्ति अनेन, इसके द्वारा वास करते हैं। वसन्ति अनेन, दे लिव बाय दिस इति। केन एतत् सर्वं वसन्ति, एते सर्वे वसन्ति, by whom all these bhutas were living, तत्र सः वसुः इति। वस् धातु, वस् धातु वसति इति वयं शब्दं प्रयोगं कुर्मः। वसति, लिव्स् इति, वसति इति वयं प्रयोगं कुर्मः। रत्नम् इत्यपि अस्ति एतस्य एकं। रत्नं, धनम् इत्यपि वसु शब्दस्य पर्यायवाची शब्दः एकः अस्ति। रत्न को भी वसु कभी प्रयोग किया गया है। पुनः धनम् इत्यपि वसु शब्देन प्रयुक्तमस्ति। यथा रघुवंशे तत्र यथा रघुः बलमार्तभयोपशान्तये विदुषां सकृतये बहुश्रुतं वसु तत्र विभोर्न केवलं गुणवत्तापि परप्रयोजनम् इति। वसु शब्दः धनम् इति विषये प्रयुक्तमस्ति। वृद्धौषधं, पुनः वृद्धौषधम् इत्यपि किमपि अस्ति वसुः इति। वृद्धानाम् औषधं, वृद्धों का औषध है, ऐसा भी कोश में है। श्यामम् इति अपि अस्ति। श्यामम् इत्युक्ते वैट् इति खलु। अस्तु, इति मेदिनी। पुनः हाटकम् इत्यपि किमपि अस्ति, अहं न जानामि। जलम् इत्यपि अस्ति वसु शब्देन इति सिद्धान्तकौमुद्याम् उणादिवृत्तिः। वसु इति विषये एवमपि अस्ति। पुनः पुल्लिङ्गे वसु शब्दः अस्ति। नपुंसकलिङ्गे वसु शब्दस्य विषये वयं चर्चितवन्तः। वसु शब्द इन नपुंसकलिङ्ग वि डिस्कस्ड। रत्नं, धनम् इत्यादि। पुल्लिङ्गे अपि अस्ति वसति इति श्रूयते वा? न श्रूयते। कर्तनम् अभवत्।
भवती कथम् अस्ति भगिनि? आम्, अहं सम्यक् अस्मि। भवती कथम् अस्ति? सम्यक् एव। अत्र अ, ग्रीष्म ऋतु आगतं वा? आम् आम् सत्यम्। बहु उष्णमस्ति वा तत्र? बहु न अस्ति, किन्तु किञ्चित् अस्ति। आम् ओ अस्तु। आम्, तत्र कथम् अस्ति? बेङ्गलूरुनगरे तु एतस्मिन् वर्षे किञ्चित् न्यूनम् अस्ति। न्यूनम् अस्ति गतवर्षं खलु? तु किञ्चित् अधिकम्। आम्, हा इदानीं हा। बहुवारं वर्षमपि वृष्टिः अपि आगतम्। ओहो, एवं वा? हा। ओहो। भवतः समीपे पक्षिणां आम् आम् ध्वनिः श्रूयते। आम्, बहु ध्वनिः कुर्वन्ति। आम्। तदा किं शुकानि बहु अस्ति। शुका पोपट्। ओ हा शुकाः बहवः आम् सन्ति वा? हा, सम्यक्। क्षम्यतां, श्रूयते वा? आमाम्। आम्। अस्तु, तर्हि वसु इति विषये किमस्ति? वृद्धौषधं जलं, हा, एतत् पुल्लिङ्गे वकवृक्षः इति किमपि अस्ति। वकवृक्षः, अनलः, रश्मिः, गणदेवता विशेषः। कोई गणदेवता विशेष है, मतलब ग्रुप वाले देवता। वसु गणदेवता विशेषः इत्यमरः। स च अष्टसङ्ख्यातः, 8 संख्या के गणदेवता है। यथा धरो ध्रुवश्च सोमश्च विष्णुश्चैव अनिलो नलः प्रयू प्रत्यूषश्च प्रभासश्च वसवोष्टौ वसवोष्टौ क्रमात् स्मृताः। 8 वसु ऐसे क्रम से सुना गया है। धरो ध्रुवश्च सोमश्च विष्णुश्चैव अनिलो नलः। धरः इत्युक्ते पृथिवी, ध्रुवः ध्रुव नक्षत्रं, सोमः सोमः चन्द्रः, विष्णुः सूर्यः, विष्णुश्चैव अनिलः, अनिलः वायुः, अनलः एषः कः? अनलः अग्निः, प्रत्यूषः, प्रत्यूषः इत्युक्ते न जानामि, प्रभासः इति प्रकाशः। इत्येवम् 8 क्रमात् वसवः स्मृताः इति भारतः। दक्षो द्वितीय जन्मनि षष्ठमन्वन्तरे असिक्रियां पत्न्यां षष्ठीकन्या जनयामास। ता प्रजाः पतिभ्यो दत्तवान्। धर्माय 10, तासां शिवमल्ली पशुपत एकाष्ठिलो वृको वसुः इति भारतप्रकाशस्य पूर्वखण्डे प्रथमभागे। किमपि अस्ति न ज्ञातं। वसुः इति दीप्तिः, वृद्धौषधं, पुनः इति शब्दरत्नावलिः। वसुः मधुरं, शुष्कम् इत्यपि प्रयोगः। पुनः बकपुष्पम् इत्यपि अस्ति। बहु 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 शब्दाः सन्ति, समानार्थकशब्दाः। शिवमल्ली, एकशील, पाशुपत इत्येवं किमपि। मन्दारश्चार्कपर्णोऽत्र शुक्ले लर्कप्रतापसौ। शिवमल्ली पशुपत एकाष्ठीलो बुको वसुः इति एवं किमपि पुष्पस्य अपि नाम अस्ति। अस्तु, तर्हि एतावत् एतस्य विषये लब्धं। धने रत्ने वृद्ध्यौषधे। पुनः अष्टवसूनां विषये किमपि लभ्यते वा? 8 वसुओं के बारे में कुछ मिल जाता है तो देख ले। अत्र अष्टवसु विषये धारा, पृथ्वी का प्रतिनिधित्व
करती है। धारा इति पृथिव्याः प्रतिनिधिः अस्ति इति। तर्हि पृथिवी नाम का? केवलं यथा सौरमण्डले तृतीयग्रहं यदस्ति सूर्यस्य भ्रमणं यत् करोति सा एव पृथिवी अस्ति वा इति प्रश्नः भवति। नास्ति, एवं तु न स्वीकृतं। पृथ्वी इत्युक्ते यद् धरति, जो धारण करती है वो पृथ्वी एवं तत्र स्वीकृतं। तर्हि सा कथं धारिता भवति? पृथ्वी कैसे धारण होती है? यथा अस्माकम् अनुभवेन तत्र यत् ज्ञानमस्ति, जो ज्ञान है, यत् ज्ञानमस्ति, स्थूलं शरीरम् एवं गृह्णाति खलु, स्थूल शरीर को ग्रहण करता है। पुनः किमपि स्थूलं रूपम् अस्ति, सर्वान्तिम तत्त्वम् इति, सबसे अंतिम तत्व जो है वो पृथ्वी है। पंचमहाभूतेषु सर्वान्तिमं पृथ्वी इत्युक्ते सर्वादिमं किमस्ति, सबसे पहले उत्पन्न होने वाला, तत्र बुद्धिः इति। पहले बुद्धि आता है, बुद्धि के बाद बुद्धि अहंकारः इति, तदनन्तरं बुद्धि अनन्तरम् अहंकारः, अहम् अहम् इति। अनन्तरं पञ्चतन्मात्राणि इत्युक्ते शब्दस्पर्शरूपरसगन्धाः, शब्दस्पर्शरूपरसगन्ध। पुनः पञ्चेन्द्रियाणि, पञ्चकर्मेन्द्रियाणि, अ, पञ्च पञ्चप्राणाः, पाञ्चप्राण, पुनः मनः, एक मन, एवम् अनन्तरं पञ्चभूतानि इति, पाञ्चभूत। तर्हि तदपि क्रमात् अ, आकाशः, वायुः, अग्निः, आपः, पृथिवी इति सर्वान्तिमं तत्र तत्त्वम् अस्ति। अ, सर्वान्ते तदागच्छति, सबसे अंत में वो आता है। तर्हि पृथ्वी का प्रतिनिधित्व करती है धारा। तत्र अनिलः वायोः प्रतिनिधिः इति, आपस् जलस्य प्रतिनिधिः, अनलः अग्नेः प्रतिनिधिः। और प्रभासः, प्रभासः प्रकाशस्य, सोमः चन्द्रमसः, पुनः द्रोणः इति अस्ति वा? पुनः प्रत्यूषः इत्युक्ते भोर का प्रतिनिधि। अहं न जानामि भोर इत्युक्ते प्रत्यूषः इति विषये। उक्तवान्, क्षम्यतां, भवान् उक्तवान् खलु ओ, DTW डौन् इत्युक्ते प्रत्यूषम् इत्युक्ते प्रातःकालः इति। आम्, सूर्योदयपूर्वे ब्रह्ममुहूर्तसमये ओ, सूर्योदय आदौ प्रत्यूषकाले जपकृत्स्नम् इति आगच्छति। प्रत्यूषकाल में जप करना चाहिए। अस्तु, सूर्योदयः इति इत्यादि अस्ति। एतत् एकम् अष्टवसूनां विषये एकं चिन्तितं। पुनः किमस्ति वसु इति विषये? अस्तु, एतत् अष्टवसु वसवः, एतेषां कथा का अस्ति, जानन्ति वा? तत्र अहम् उक्तवती खलु एवं हम्म? एका कथा अहं जानामि। ते हम्म, अष्टवसु आसीत् खलु, ते हम्म। वसिष्ठस्य कामधेनु आसीत् खलु, गौ, ते चौर्यं कृतवान्। तत्र भीष्मपितामहः आसीत्। एषः दर्शयति, कथा अत्र अस्ति, पश्यतु पश्यतु इति दूरवाण्याम् अत्र दर्शयति। मम मुखस्य पुरतः संस्थापयति। अहं वदामि अधुना पठामि चेत् सम्यक् न भवति इति। सर्वं पठन्, यदि पठितमस्ति तर्हि कथयामः सम्यक् भवति खलु, पूर्वं पठितं वदामः। अस्तु, किमस्ति, का कथा अस्ति, वदतु। आम्, ते अष्टवसु आसीत् खलु, ते भ्रमणं कुर्वन्ति आसन् कुत्र भ्रमणं कुर्वन्ति? कुत्रापि केवलं भ्रमणं। तदा ते किं दृष्टवान्, गौ, कामधेनु गौ। तर्हि हम्म। भीष्मपितामहः आसीत् खलु, तस्य पत्नी आसीत्, सा उक्तवती मह्यम् अपेक्षितं। भीष्मपितामहस्य हा, पत्नी, तत्
पूर्वे सः तु सः तु वास्तविकरूपे वसु आसीत् खलु। अनन्तरं तस्य एवं देवव्रत नामक एवं पुत्र अभवत् शान्तनु गङ्गास्य। किन्तु ओरिजिनल् सः तु अष्टवसु अस्ति खलु। तर्हि तस्य पत्नी एवं पृष्टवती मह्यं तत् अपेक्षितं। तर्हि सः चौर्यं कृतवान्। तर्हि अन्य सप्तवसु केवलं किं सहकार दत्तवान्। कः चौर्यं कृतवान्? कामधेनु गौ। कं कामधेनु गोः हा चौर्यं कः कृतवान्? अष्टवसु। ओ किन्तु अष्टवसवः तत्र कृतवन्तः। एकवसु मुख्यरूपेण चौर्यं कृतवान्। अन्य सप्त किं केवलं सहकार दत्तवान् एवं ज्ञातं वा? आम्। तर्हि अनन्तरं वसिष्ठमुनिः तु ज्ञातवान् कि मम गौ कः केन चौर्यम् अभवत्। तर्हि सः किं श्रापं दत्तवान्। तर्हि अनन्तरं गङ्गास्य अपि सा अपि श्रापिता आसीत्। तर्हि तस्यापि जन्म पृथ्वीलोके मनुष्यलोके भवितव्यम् आसीत्। अतः गङ्गा एवं किं प्रार्थना कृतवती। अष्टवसु प्रार्थना कृतवान् कि अस्माकं जन्म गङ्गा से पुत्र एवं किं यदि भवति चेत् अस्माकं कल्याणं भवति। तर्हि अतः गङ्गा किम् एकैकवसु जन्म भवति शान्तनु गङ्गास्य। सा किं नद्यां मध्ये सा किं तत्र स्थापितवती नद्यां मध्ये। किन्तु अष्टवसु आसीत् अष्टम। सः चौर्य कृतवान् खलु। अन्यतो केवलं सहकार दत्तवान्। सः चौर्य अतः तस्य जीवनं बहु दीर्घ भविष्यति एवं वसिष्ठमुनिः उक्तवान्। किमर्थं भवान् तु चौर्यं कृतवान्, अन्यतो केवलं सहकार दत्तवान्। अतः एवम् अस्ति। अतः तर्हि मुख्यतया भीष्मपितामहः तत्र अष्टवसूनां यत्र अष्टसङ्ख्या अस्ति तत्र बहु मुख्यमस्ति। सर्वत्र तेषां निवासः अस्ति। यदि ज्ञानम् इति यदि भवति तर्हि यत्र यत्र ज्ञानमस्ति अस्माकं कृते जलं विना किमपि न ज्ञायते खलु। जलम् अपि अस्ति, सोमः अपि अस्ति। सोमः पोषकः अस्ति, अस्मान् पोषयति। पुनः अनिलः, अग्निः अपि आवश्यकम्। इत्युक्ते बहु मुख्यजनाः सन्ति। पुनः ध्रुवः इति किमर्थम् इति चेत् ध्रुवपदम् इति किमपि भवेत्, शाश्वतम् इति। इत्युक्ते सर्वम् अष्टसङ्ख्या या अस्ति सर्वत्र तत्र तेषां निवासः अस्ति, अथवा सर्वं तेषु निवसन्ति। सब कुछ उन्हीं में रहते हैं। तर्हि एतदस्ति। किन्तु एतत् विभागः मूलतत्त्वस्यैव विभागः भवति खलु। मूलतत्त्व का ही विभाग होता है। तर्हि विभागं विना वसु इति शब्दं पश्यामः तर्हि वासुदेवः इति एवं पुनः तत्र एक परमात्मनः विषये। अस्ति। पुनः एक एवम् अस्ति खलु तत् सृष्टिस्य निर्माणं कृतवान् तदा 14 मनु अश्विनी कुमार अष्टवसु एवं किमपि 32 ओ एवं सृष्टिकाले एवं सञ्जातम् इति समुद्रमन्थने। अष्टवसु 14 मनु अश्विनी कुमार चतुर सनत कुमार एवं सृष्टि जातं खलु आदौ एवम् अस्ति। तत्रापि अष्टवसु अस्ति। ओहो तत्रापि अस्ति। तत्र अश्विनौ मरुतस्तथा इति किमपि आगच्छति। अस्तु भवतु। एवं वसुः इति विषये चर्चितव्यम्
अस्ति चिन्तनीयम्। अत्र कः सर्वत्र निवसति, सर्वत्र एतादृशं किम् अस्ति इति विषये चिन्तयामः। अधुना अत्र भवतु, समापयामि। यथा यद् रहस्यमस्ति सर्वेषु ग्रन्थेषु अथवा भारतीयग्रन्थेषु, रहस्यज्ञानं तथा मम नास्ति। रहस्यं यदि कश्चन जानाति सः वदति चेत् इतोपि सम्यक् भवेत्। भवतु, अद्य अहम् अत्रैव समापयामि। पुनर्मिलामः। धन्यवादः। धन्यवादः। श्वः वसुमनाः सत्यः इत्यादि पश्यामः। यदपि वयं श्वः यथाशक्ति प्रयासं कुर्मः अत्र पठितुं, सर्वं वयं ज्ञास्यामः इति तु नास्ति, सब कुछ हम जान लेंगे ऐसा तो नहीं। श्वः भविष्यति वदतु। किल? भवति। अस्तु। अस्तु। धन्यवादः। कृष्णार्पणमस्तु।